శ్రీ విష్ణు శతనామ స్తోత్రం మీరు మొదటిసారిగా నా ఛానల్ చూస్తున్నట్టయితే మీరు సబ్స్క్రైబ్ చేసుకుని అందరికీ షేర్ చేసి సహకరించండి నా ఛానల్లో ఆల్రెడీ వివిధ స్తోత్రాలు చేసి పెట్టాను వాటిని విని భగవంతుని కృపకు కండి వివిధ రకాల ప్రయోజనాలను పొందండి థ్యాంక్ యూ వాసుదేవం వామనం జలసాయనం जनार्दनं हरिं कृष्णं श्रीवक्षं गरुडध्वजं वराहं पुण्डरीकाक्षं जृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णुम् अनन्तमजमव्ययम् नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनम् गोवर्धनोत्तरं देवं भूधरं भुवनेश्वरम् वेत्तारं यज्ञपुरुषं यगन यज्ञेशं यज्ञवाहकम् यगन चक्रपाणिं गदापाणिं शङ्कपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवासनम् त्रिविक्रमं त्रिकालग्नं त्रिमूर्तिं नन्दिकेश्वरम् रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं शीषं मङ्गलं मङ्गलायुधं दामोदरं दयोपेतम् केशवं केशिसूदनम् परेण्यं वरदं विष्णुम् आनन्दं वसुदेवजम् दीप्तं, पुराणं पुरुषोत्तमं सकलनिष्कलं शुद्धं निर्गुणं गुणशाश्वतम् हिरण्यतनुसङ्काशम् सूर्यायुतसमप्रभं मेघश्यामं चतुर्बाहु कुशलं कमलेक्षणम् ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितम् सर्वज्ञं सर्वरूपस्थवं सर्वेशं सर्वतोमुखम् ज्ञानं कूटस्थमचलम् परमं प्रभं, योगीशं योगनिष्णातं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नाम दिव्यम् वैष्णवं खलु पापहम् व्यासेन कथितं पूर्वम् सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स्वभावेद्वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुया चान्द्रायणसहस्राणि कन्यादानशतानि च गवां लक्षसहस्राणि मुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः इति श्रीविष्णुशतनामस्तोत्रं सम्पूर्णम् यदक्षरपदभ्रष्टं मात्रा हीनं तु यत् तत्सर्वं क्षम्यतां देवानारायण नमोऽस्तु ते सर्वं श्रीकृष्णार्पणमस्तु